अथ श्री प्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि, संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमेश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्रः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्थालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्तास्थितः सेवन्ति तमनुप्रदोषसमये देवं मृणानि पतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं। पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चा दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री उमामहेश्वरीस्तोत्रम्। श्रीगणेशाय नमः। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणो नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितिदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वक्षदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्भृदाभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽघ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्तास्थितः सेवन्ति तमनुप्रदोषसमये देवं मृणानि पतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चा दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री उमामहेश्वरीस्तोत्रम्। श्रीगणेशाय नमः। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणो नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितिदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वक्षदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्भृदाभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते सतायुरान्ते शिवलोकमेति। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्रः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर् देवाः समन्ता स्थिताः सेवन्ति तमनुप्रदोषसमये देवं मृणानि पतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चा दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री उमामहेश्वरीस्तोत्रम्। श्रीगणेशाय नमः। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणो नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां। पञ्चाक्षरी पञ्जररञ्जिताभ्यां। प्रपञ्चसृष्टिस्थितिसंहृताभ्यां। नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम्। अत्यन्तमासक्तहृदम्बुजाभ्याम्। अशेषलोकैकहितङ्कराभ्यां। नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां। कङ्कालकल्याणवपुर्धराभ्यां। कैलासशैलस्थितिदेवताभ्यां। नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्यां। अशेषलोकैकविशेषिताभ्यां। अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां। नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां। रविन्दुवैश्वानरलोचनाभ्यां। राकाशशङ्काभमुखाम्बुजाभ्यां। नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां। जरामृतिभ्यां च विवर्जिताभ्यां। जनार्दनाम्बोद्भवपूजिताभ्यां। नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां। बिल्वक्षदामल्लिकदामभृद्भ्यां। शोभावती शान्तवतीश्वराभ्यां। नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां। जगत्त्रयीरक्षणबद्भृदाभ्यां। समस्तदेवासुरपूजिताभ्यां। नमो नमः शङ्कर पार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां। भक्त्या पठेद्द्वादशकं नरो यः। स सर्वसौभाग्यफलानि भुङ्क्ते। शतायुरान्ते शिवलोकमेति। सत्यं ब्रवीमि परलोकहितं ब्रवीमि। सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः। सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे। येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य। कुर्वन्त्यनन्यमनसो घृसरोजपूजां। नित्यं प्रविद्य धनधान्यकलत्रपुत्र। सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं। गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ। स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्तास्थितः। सेवन्ति तमनुप्रदोषसमये देवं मृणानि पतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य। विद्याधरामरवराप्सरसां गणाश्च। येन्ये त्रिलोकनिलया सहभूतवर्गः। प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव। पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधनेज्यमाने। सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः। प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चा दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री उमामहेश्वरीस्तोत्रम्। श्रीगणेशाय नमः। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणो नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां। कैलासशैलस्थितिदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वक्षदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयैरक्षणबद्भृदाभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्तास्थितः सेवन्ति तमनुप्रदोषसमये देवं मृणानि पतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो। जय चन्द्रार्धशेखर। जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन। जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चा दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री उमामहेश्वरी स्तोत्रम्। श्रीगणेशाय नमः। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणो नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितिदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वक्षदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्भृदाभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्रः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्तास्थितः सेवन्ति तमनुप्रदोषसमये देवं मृणानि पतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चा दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री उमामहेश्वरीस्तोत्रम्। श्रीगणेशाय नमः। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणो नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितिदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वक्षदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्भृदाभ्यां समस्तदेवासुरपूजिताभ्यां। नमो नमः शङ्कर पार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां। भक्त्या पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्तास्थितः सेवन्ति तमनुप्रदोषसमये देवं मृणानि पतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे। जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले। सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं। ब्राह्मणान् भोजयेत् पाश्चा दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री उमामहेश्वरीस्तोत्रम्। श्रीगणेशाय नमः। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणो नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितिदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वक्षदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्भृदाभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे। येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्रः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽघ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्तास्थितः सेवन्ति तमनुप्रदोषसमये देवं मृणानि पतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चंद्रार्धशेखर जय कोट्यर्क संकाश जयानंत गुणाश्रय जय भद्र विरूपाक्ष जयाचिन्त्य निरंजन जयनाथ कृपा सिंधो जय भक्तार्तिभंजन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चा दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री उमामहेश्वरी स्तोत्रम्। श्रीगणेशाय नमः। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणो नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चिविष्णुन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितिदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वक्षदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्भृदाभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्रः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवाः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्थालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्तास्थितः सेवन्ति तमनुप्रदोषसमये देवं मृणानि पतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चा दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री उमामहेश्वरीस्तोत्रम्। श्रीगणेशाय नमः। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणो नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितिदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वक्षदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्भृदाभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति।